किसान विवेकानंद शैक्षणिक शोध संस्थायाः संस्कृत दर्शन विभागाध्यक्षः स्वामी जपसिद्धानंद महाराजाः अनन्य प्रोक्ते गतिरत्र नास्ति इत्युपनिषत्। अर्थात प्रोच्यमान ब्रह्मात्म भूतेन अपृथक दर्शिना आचार्येण ब्रह्मणि प्रोक्ते अगतिः अन्यावगतिर्वा नास्ति। ये तावत् कर्मयोगं स्वजीवने आचरन्ति तादृशाणां महाराजाणां मुखकमलात् कर्मयोगस्य माहात्म्यं श्रुतवतां श्रेयः निश्चितम्। तादृशाः स्वामिनः अस्माभिः अद्य प्राप्ताः। एते महाराजाः व्याकरणे अद्वैते च पारङ्गमाः सन्ति। एतेषां वचस्सु द्वे वैशिष्ट्ये महाराजः मितं सारञ्च वचः वक्ति, अपि च शुद्धम् अपि च स्पष्टम् उच्चारणम् एतेषां वचस्सु वैशिष्ट्यम्। साम्प्रतं स्वविषयं प्रस्तोतुं महाराजाः प्रार्थ्यन्ते। श्री गुरुभ्यो नमः। हरिः ओम। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपान्तां शारदां प्रणमाम्यहम्। अस्मत् महाविद्यालयपक्षतः महाराजानां सम्माननं कुर्वन्ति अस्माकं महाविद्यालयस्य प्राध्यापिकाः। साम्प्रतं महाराजाः सम्प्रार्थ्यन्ते यत् स्वविषयं प्रस्तुवन्तु इति। ओम नमो भगवते रामकृष्णाय। श्री सीताराम वैदिक आदर्श संस्कृत महाविद्यालयस्य सर्वे विद्वांसः अध्यापकाः विदुष्यः अध्यापिकाः छात्राः शोधकर्तारः सेवाव्रतिनः कर्मचराः अन्ये च सर्वे समागताः। सर्वेषां ज्येष्ठानां प्रीतिपूर्वकं नमस्काराः। छात्राणां शोधकर्तॄणां च शुभाशयाः। प्रमोदस्य अयम् अवसरः श्रीमद्भगवद्गीतायां कर्मयोगः तस्य सामाजिकः पक्षः इति एतत् विषयम् आलक्ष्य सप्तदिनात्मकम् इदं कार्यसत्रं वर्कशॉप आयोजितं विद्यते अनेन महाविद्यालयेन इति। भगवतः श्रीकृष्ण परमात्मनः मुखारविन्दात् आगतः तत्त्वसमूहः
श्रीमद्भगवद्गीता इति प्रथते। अस्यां गीतायां वयं सर्वे जानीमः प्रत्येकम् अध्यायः योगः इति उच्यते। प्रत्येकम् अध्यायः मोक्षोपायत्वेन महद्भिः आचार्यैः व्याख्यातः। स्क्रीन् भवति वा? अस्मिन् प्रथमसत्रे तात्विकं भाषणं विधेयम् इति निवेदितः यथामति चेष्टे। विषयः एवम् उपात्तः अस्ति, अभ्युदय निःश्रेयस साधनं कर्मयोगः इति। सामाजिकपक्षः विचारणीयः अस्ति अस्माभिः। अतः समाजे च द्विविधौ जनौ भवतः, अभ्युदयार्थी निःश्रेयसाकाङ्क्षी च। उभयोः अपि कर्मयोगः कथं सहकुरुते इति विचार्यम्। अस्मिन् च विचारे वयं यथा योग्यं भगवत्पादाचार्याणां, श्री शंकराणां, श्रीमद् रामानुजाचार्यादीनां च भाष्यम् अवलोकयामः। अपि च श्रीमद् विवेकानंद स्वामी पादानां व्याख्यानुगुण्येन च समीक्षणं करिष्यामः। श्रीमद् भगवद्गीतायाम् 18 अध्यायाः। সাধারণত জানা করে দেখুন নিশ্চয় কোনো
ध्यायतीव बकः ध्यायतीव पृथिवी ध्यायतीव पर्वतः इति उपमोपादानात् भगवत्पादाचार्यैः उक्तमिदम् उपमादिषु एवं खलु प्रयुञ्जते जनाः इति दर्शितम्। अन्ततः उच्यते तैलधारावत् सन्ततः अविच्छिन्न प्रत्ययो ध्यानम् ध्यानम् एव योगः ध्यानयोगः इति। प्रसिद्धान् इमान् योगान् विहाय अन्येपि योगाः उक्ताः गीतायां। यथा 13 अध्याये ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये सांख्येन योगेन कर्मयोगेन चापरे इत्युक्त्वा तत्र अन्ते उच्यते श्रुतिपरायणाः इति। ये इमान् योगान् अनुसर्तुं न क्षमाः एते येषाम् ईदृशं सामर्थ्यं नास्ति ते किं कुर्युः इत्युक्तौ ज्ञानिनां वचांसि श्रुत्वा तदनुसारेण शनैः शनैः येषु योगेषु कस्यचन अनुसरणार्थं सामर्थ्यं प्राप्नुयुः ते श्रुतिपरायणाः। अयमपि कश्चन मार्गः तत्र निवेशितः अस्ति भगवता। तर्हि श्रुतिपरायणता अपि कश्चन योगः। का इयम् इत्युक्ते श्रुतिपरायणाः के? श्रुतिः श्रवणं तदेव परमम् अयनं गमनम् इत्युक्ते मोक्षमार्गप्रवृत्तौ परं साधनं येषां ते श्रुतिपरायणाः इत्युक्ते श्रवणमात्रेणैव ये मोक्षमार्गे प्रवर्तन्ते अथवा श्रुत्वा ज्ञात्वा शनैः शनैः प्रयतन्ते ते श्रुतिपरायणाः। केवल परोपदेश प्रमाणाः इमे स्वयं विवेकरहिताः इत्यभिप्रायः। तेषां भावः श्रुतिपरायणता। अयं क्रमः बहु कालात् एव प्रवर्तमानः। कः क्रमः? श्रवणादुन्नतिः अथवा श्रवणेन साधनेन उन्नतिः इति अयं क्रमः बहु कालात् प्रवर्तमानः। इत्युक्तौ निरुक्तेऽपि वयम् इदं पश्यामः। अन्ये श्रुतर्षयः इति प्रथमे आदौ एव यास्काचार्येण तत्र पुनः दुर्गाचार्यवृत्तौ च लभ्यते। वस्तुतः ऋषिः इत्युक्ते यः स्वयमेव अतीन्द्रियं पश्येत्। तथा न सर्वे समर्थाः भवन्ति। तेषां कः उपायः इत्युक्ते तेषां मुखात् श्रुत्वा ये ऋषयः सञ्जाताः ते श्रुतर्षयः इति उच्यन्ते। तथा इमे इति वयं ग्रहीतुं शक्नुमः। पुनश्च कर्मयोगः प्रसिद्धः। अयमेव अद्य विषयः अस्ति सत्रस्य। तत् किञ्चित् विशदं पश्यामः। कर्मयोगः इति किम्? कर्मयोगपदम् आचार्याः नाना व्याख्यातवन्तः। आदौ योगः इत्यस्य अर्थः अयं करणसाधनशब्दः। युज्यते अनेन इति योगः। कर्म एव योगः कर्मयोगः। भगवत्पादाः वदन्ति ईश्वरार्पणबुद्ध्या अनुष्ठीयमानं घटनरूपं योगार्थत्वात् योगः उच्यते गुणतः। तर्हि नायं मुख्यवृत्तिनिष्पन्नः शब्दः अथवा मुख्यवृत्त्या अयं शब्दः इममर्थं न ब्रूते। गौणः अयं प्रयोगः। योगार्थत्वात् योगः इति उच्यते। कः तथा उच्यते? साधनभूतः पदार्थः। तत् घटनरूपम् इत्युक्तम् आचार्येण। तेन योगेन सत्त्वशुद्धिज्ञानोत्पत्तिद्वारेण आत्मना आत्मानं पश्यन्ति इति भावः। कर्मनिष्ठायाः
ज्ञाननिष्ठा प्राप्ति हेतुत्वेन पुरुषार्थ हेतुत्वं न स्वातन्त्र्येण इति इदं अवधेयमिदं। साक्षात् तत् साधनं न भवति, ज्ञाननिष्ठा प्राप्ति हेतुत्वेन पुरुषार्थ हेतुत्वं। कः अर्थः? तर्हि स्तरः कथम् आगतः? पुरुषार्थः प्राप्यः, परमपुरुषार्थः मोक्षाख्यः, तस्य हेतुः ज्ञानं, ज्ञानस्य हेतुः ज्ञाननिष्ठा। ज्ञाननिष्ठा इत्युक्ते ज्ञानप्राप्तौ यानि साधनानि, यानि लक्षणानि भवेयुः अधिकारिणि, तानि ज्ञाननिष्ठा शब्देन उच्यन्ते। ज्ञाननिष्ठायाः हेतुः कर्म इति आगतम्। इत्युक्ते चतुर्थे सोपाने नीचैः तिष्ठति कर्म इति प्राप्तम्। इदं युक्तिपूर्णमपि अस्ति, अनुभवेनापि गम्यते। अनुभवेनापि गम्यते। कथम् इत्युक्ते ज्ञानं तु हृदये भाति, भायात् वा, तस्य हेतुः ज्ञाननिष्ठा। ज्ञाननिष्ठा इत्युक्ते अधिकारिणि यानि भवेयुः लक्षणानि तानि तत्सम्पत्, तस्य हेतुः कर्मयोगः इति साधु एव उक्तम्। अनुभवेन कथं ज्ञायते? वयम् अध्ययनार्थम् उपविशामः चेत् 5 निमेषेषु निद्रां गच्छामः। छात्राः पुरतः उपविष्टाः, अध्यापकः यदा व्याख्याति शास्त्रम्, अल्पेन कालेन तन्द्रां प्राप्नुवन्ति। अनेन ज्ञायते अस्मिन् इतोपि ज्ञाननिष्ठा नास्ति इति ज्ञायते। तर्हि तेन किं करणीयम्? आदौ सः तस्य प्रकोष्ठं परिष्करोतु। शरीरे मनसि च आवृतं यद् तमः, तस्य अपसरणार्थम् इदम् आदौ आवश्यकम्। इदं कुर्वन् जनः यदा शुद्धिमाप्नुयात्, ततः परं ज्ञाननिष्ठार्हतां प्राप्नोति। ज्ञाननिष्ठा एव अर्हता, तस्यापि अयम् अर्हः नास्ति सम्प्रति। कर्मयोगः तत्र सहकुरुते इति कृत्वा अस्मासु अत्यन्तं प्रासङ्गिकताम् आवहति कर्मयोगः। शङ्करानन्द सरस्वती स्वामिनः वदन्ति, एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु इति उक्तं भगवता। तर्हि कः अयं? बुद्धिद्वयम् उक्तं खलु, साङ्ख्ये बुद्धिः योगे बुद्धिः च। तर्हि साङ्ख्ये बुद्धिः कीदृशी? ब्रह्म साक्षात्कार लक्षणा, तत्सहकारिणी, तत्र साधनभूता। कर्मणि बुद्धिः कीदृशः, विकीदृशी भवेत् इत्युक्ते युज्यते अभ्युदयः अनेन इति योगः। कर्म एव योगः, कर्मयोगः। भगवत्पादाचार्यैः अपि इदम् उक्तमस्ति। तत् अत्र द्वयम् अस्ति, द्वे निष्ठे प्रोक्ते, एका ज्ञाननिष्ठा, अन्या कर्मनिष्ठा, योगनिष्ठा च। मधुसूदन सरस्वती स्वामिनः एवमाहुः, कर्म एव इत्युक्ते कर्म एव योगः, कर्मयोगः। तत्र कथं, केन युज्यते? तदुक्तं, युज्यते अन्तःकरणशुद्ध्या अनेन इति व्युत्पत्त्या योगः। इत्युक्ते अन्तःकरणशुद्ध्या अनेन युज्यते इत्युक्ते कर्म कुर्वन् जनः अन्तःकरणशुद्धिं प्राप्तः सन् समर्थः, योग्यः भवति इति कृत्वा अन्तःकरणशुद्धिद्वारा ज्ञानभूमिकारोहणार्थं कर्मयोगः उपास्यः। कर्मयोगः कस्य कृते इत्युक्ते, कर्मयोगः किम् अस्माकम् अपेक्षितं न वा इति प्रश्नः। कस्य कृते अयं योगः उच्यते? भगवत्पादाचार्याः स्फुटम् उक्तवन्तः,
प्रवृत्तिमार्गे निवृत्तिमार्गे स्थितानां सर्वेषाम् अपि कर्मयोगः उपादेयः अस्ति। अभ्युदयम् अभिलषतां कर्मयोगः, निःश्रेयसं प्रेप्सूनाम् अपि कर्मयोगः पारंपर्येण सहकरोति, साक्षाच्च सांख्ययोगः इति अयं प्राथमिकः विवेकः। तथा हि शंकराचार्यैः स्पष्टम् उक्तं, शास्त्रस्य प्रवृत्ति निवृत्ति विषयभूते द्वे बुद्धि भगवता निर्दिष्टे, सांख्ये बुद्धिः योगे बुद्धिः इति च। लोकेऽस्मिन् शास्त्र सत्यं द्विधा निष्ठा इति अस्मिन् श्लोके एव आचार्यैः इदम् एवं व्याख्यातं। लोकेऽस्मिन् शास्त्रार्थानुष्ठानाधिकृतानां त्रैवर्णिकानां द्विविधा द्विप्रकारा निष्ठा स्थितिः अनुष्ठेय तात्पर्यं पुरा पूर्वं सर्गादौ प्रजाः सृष्ट्वा तासाम् अभ्युदय निःश्रेयस प्राप्ति साधनं वेदार्थ संप्रदाय समाविष्कुर्वता वेदार्थ संप्रदायम् आविष्कुर्वता भगवता प्रोक्ता सर्वज्ञेन ईश्वरेण इति एवं दर्शितवन्तः। मुमुक्षूणां कर्मयोगः उपायः भवति पारंपर्येण इत्युक्तं। कथम् अथवा किमर्थम्? अस्माकं साक्षात् उपायः एव अपेक्षितः, न तु पारंपर्येण सह कुरुते यः इति यदि उच्यते, तत्र इदं मनसि स्थापनीयं। ये ज्ञानयोगे सम्प्रति एव अधिकारिणः न, तेषां कृते अयमेव उपायः सुलभः। ज्ञानयोगे अनधिकारिणां कर्मयोगः आदौ उपास्यः, येन ज्ञाननिष्ठा आसाद्येत। तथा हि भगवत्पादाः वदन्ति, सांख्ये परमार्थवस्तु विवेक विषये बुद्धिः ज्ञानं साक्षात् शोकमोहादि संसार हेतु दोष निवृत्ति कारणम्। योगे तु तत्प्राप्त्युपायेन निस्संगतया द्वंद्व प्रहाण पूर्वकम् ईश्वराराधनार्थे कर्मयोगे कर्मानुष्ठाने समाधि योगे च इमाम् अनन्तरमेव उच्यमानां बुद्धिं शृणु इति तत्र व्याख्यातम्। अनेन इदं ज्ञातं, साक्षात् कारणं शोकमोहादीनां निरासे सांख्ययोगः, तत्प्राप्त्युपायेन निस्संगतया कृतं कर्म अपि साधनम् इति ज्ञातम्। रामानुजाचार्याः एवं वदन्ति, विषयव्याकुल बुद्धियुक्तानां कर्मयोगे अधिकारः। इदम् अस्माकं जीवने वयं द्रष्टुं शक्नुमः। प्रातः आरभ्य रात्रिं यावत् विषयाणां मध्ये एव जीवामः वयं। पंचेन्द्रियाणां विषयाः, ज्ञानेन्द्रियाणां, पंचकर्मेन्द्रियाणां च ये विषयाः, एतेषां मध्ये एव वयम् आदिनं वसामः। साक्षादहं ज्ञानं प्राप्नुयाम् इति कथनं तु रभसोक्तिः एव स्यात्। अतः बहु सुष्ठु उक्तम् आचार्यैः, विषयव्याकुल बुद्धियुक्तानां कर्मयोगे अधिकारः। किमर्थम् इत्युक्ते, प्रत्येकं विषयः आकर्षति चित्तं प्रतिमुहूर्तं प्रतिक्षणं। दशसु दिक्षु विक्षिप्तं यद् चित्तं तत् ज्ञाने कथं योज्येत। अतएव विवेकचूडामणौ बहु सम्यक्तया उक्तमस्ति, शब्दादिभिः पञ्चभिरेव पञ्च पञ्चत्वमापुः स्वगुणेन बद्धाः। कुरंग मातंग पतंग मीन भृंगा नरः पंचभिरंचितः किम्।
इति बहु सुष्ठु उक्तम्। अतः इदं सुलभमस्ति, कर्म सुलभमस्ति इति आचार्यैः व्याख्यातम्। अधुना अभ्युदयस्य साधनं कर्म, निःश्रेयससाधनमपि पारम्पर्येण इति यदा उच्यते तर्हि वयम् अधुना अभ्युदयार्थिनः स्मः। वयं कथं कर्म कुर्याम इति यदि कस्यचन इच्छा स्यात्, जिज्ञासा भवेत्, तत्र उच्यते कर्मानुष्ठानस्य पद्धतिम् इत्युक्ते इति कर्तव्यता। इति कर्तव्यता इति कश्चन शब्दः, तस्य अर्थः भवति, जानन्ति सर्वे, मेथोडोलॉजी इति यद् वदामः, इति कर्तव्यता इति उच्यते। तर्हि अभ्युदयार्थिना कीदृशी इति कर्तव्यता अनुसरणीया इत्युक्ते कर्मानुष्ठाने इति कर्तव्यता का स्यात्, का पद्धतिः आश्रयणीया। अस्मिन् विषये गीतोपनिषदि, गीता एव उपनिषत्, गीतोपनिषत्, गीतोपनिषदि तत्र तत्र अध्यायेषु प्रोक्तानि तत्त्वानि रत्नकल्पानि भासन्ते मुमुक्षूणाम् अभ्युदयार्थिनां च। तानि यदि वयं संगृह्य मनसि स्थापयामः तदा अस्माकं कर्माचरणम् अर्थवत् स्यात्, फलप्रदं स्यात्। यथा उदाहरणार्थं कानिचन पश्यामः। सुखदुःखे समे कृत्वा इति अस्ति। द्वितीयाध्याये गीतायाम् अयं विचारः। कर्म यः करोति सः कथं कुर्यात् इति प्रश्नः। तत्र इदमेकं तत्त्वं किमिति, सुखदुःखे समे कृत्वा कर्म कुर्यात् इति उच्यते। द्वितीयं लाभालाभौ इमौ अपि समे पश्यन् कर्म कुर्यात्। पुनः जयाजयौ, विषयः एवं स्थापितः अत्र विद्वद्भिः, सामाजिकपक्षः कः इति। अधुना समाजे विश्वविद्यालयेषु महाविद्यालयेषु च छात्राणां या दशा दृश्यते, क्वचित् परीक्षायाम् अङ्कं न प्राप्तवान् इति आत्महननार्थम् उद्युक्तः, इदं न स्यादिति अत्र बोधः लभते। सुखदुःखे समे कृत्वा कर्म कुर्यात्। कीदृशमिदं? भगवत्पादाचार्याः व्याख्यान्ति रागद्वेषौ अपि अकृत्वा इत्येतत्। रागद्वेषौ अपि अकृत्वा इत्येतत्। किमर्थम् इदम् इत्युक्ते, सुखं रागात् कृतस्य कर्मणः फलम्, दुःखञ्च द्वेषात् प्रवृत्तस्य कर्मणः फलम्। अतः भगवत्पादाचार्यैः मूले कुठारघातः कृतः। सुखदुःखे समे कृत्वा इत्युक्तौ रागद्वेषौ अपि अकृत्वा इति स्वीकार्यम्। तथा लाभालाभौ जयाजयौ समौ कृत्वा कर्म कुर्यात् इति अयं विचारः। तृतीयः, इन्द्रियाणि मनसा नियम्य कर्म कुर्यात्। वयं जनान् पश्यामः, वित्तकोशे उपविश्य कर्म कुर्वन् अथवा कुर्वती, विद्यालयेषु अध्यापयन् अथवा अध्ययनं कुर्वन् छात्रः, तच्च अध्ययनरूपं कर्म कथं कुर्यात् इति प्रश्नः अस्माकम् अभ्युदयार्थिनः खलु अधुना। तत्र उच्यते इन्द्रियाणि मनसा नियम्य कर्म कुर्यात्। भवतां वर्गे उपविष्टः छात्रः यदा भवन्तः पाठयन्ति, सः वातायनेन बहिः पश्यन् यदि तिष्ठेत्, तस्य बुद्धौ शास्त्रम् आरोहति वा? न भवति। अतः इदम् अत्र अभ्युदयार्थिभिः अपि अयं कर्मयोगः अनुसरणीयः भवति। इन्द्रियाणि मनसा नियम्य कर्म कुर्यात्। तत्रोच्यते
आचार्यैः बुद्धीन्द्रियाणि मनसा नियम्य आरभते कर्मेन्द्रियैः वाक्पाण्यादिभिः। किम् आरभते? कर्मयोगम् आरभते। कः? असक्तः सन् फलाभिसन्धिवर्जितः यः आरभते सः विशिष्यते। नो चेत् यदि सः इन्द्रियाणि न नियमयति किन्तु कर्मयोगम् आरभते, तस्य कीदृशी दशा स्यात्? मिथ्याचारः स उच्यते इत्युक्तम्। आचार्यैः मिथ्याचारः स उच्यते इति उक्तम्। अतः अत्र सम्यक्तया उच्यते मनसा इन्द्रियाणि नियम्य सः आरभेत इति। चतुर्थः, विगतज्वरः कर्म कुर्यात् विगतसन्तापः इति भगवत्पादैः उक्तम्। विगतज्वरः कर्म कुर्यात् विगतसन्तापः इति। कः अर्थः अस्य? लोकजीवने अस्य कः अर्थः स्यात् इत्युक्तौ सर्वदा सन्तप्यमानं तिष्ठति मनः। कथम् इत्युक्ते एतत् करणेन मम को लाभः स्यात्, अथवा अनेन यद् प्राप्तव्यं तद् भवेन्न वा, अथवा कश्चन विघ्नः आपतेत् किम्, समाप्तिपर्यन्तम् इदं निर्विघ्नं निष्प्रत्यूहं गच्छेन्न वा कर्म इति सन्तप्यते मनः प्रतिक्षणम्। आङ्ग्लभाषया वदामः चेत् एङ्ग्ज़ैटी इति उच्यते अथवा टेन्शन् इति उच्यते। अयं न स्यात्, विगतज्वरः कर्म कुर्यात् इति गीतोपदेशः। पञ्चमः, मुक्तसङ्गः समाचरेत् इति आगतं खलु। मुक्तसङ्गः कर्म कुर्यात्। मुक्तसङ्गः इत्यस्य कः अर्थः? कर्मफलसङ्गवर्जितः इति भाष्यम्। कर्मफलसङ्गवर्जितः इति। इदं किमर्थम् उच्यते? वयम् अध्येतॄणां दृष्ट्या आलोचयामः। परीक्षार्थं सिद्धतां कुर्वन् छात्रः फले यदि संगम् अनुभवति, इत्युक्ते तस्य मनसि अस्ति मम एतादृशाः अंकाः, एतावन्तः अंकाः भवेयुः, तेन च अहं छात्रवृत्तिं, फेलोशिप् अथवा स्कॉलरशिप इत्यादि प्राप्नुयाम् इति तस्य फलं मनसि अस्ति। फलं मनसि अस्ति चेत् दोषः नास्ति, यतः निष्फलं कर्म न कोऽपि अनुन्मत्तः कुर्यात्। फलम् अभिलक्ष्यैव प्रत्येकं जनः प्रवर्तते इति साधु, किन्तु संगः न भवेत्। तस्मिन् क्षणे यद् करणीयं तद् विस्मृत्य फलम् एव मनसि कल्पयन् मृगतृष्णाम्भसि स्नातः इति वद् विहरन् भवति मनसा। तेन कुत्रापि न गम्यते, किमपि लक्ष्यं न प्राप्यते। अतः संगवर्जितः इत्युक्तम्। निमित्तमात्रं भव इति षष्ठः उपदेशः। निमित्तमात्रं भव इत्यस्य कः अर्थः? तत्र भगवत्पादाचार्यैः अर्थः नोक्तः। तस्मिन् एव संप्रदाये आगताः इमे शंकरानंद सरस्वती स्वामिनः ते वदन्ति न तत्र तव प्रयत्नविशेषः अस्ति इत्यर्थः। इदं कस्मिन् प्रसंगे उक्तं? द्रोणादयः भीष्मादयः सर्वे मया निहताः निमित्तमात्रं भव सव्यसाचिन् इत्युक्तम् एकादशे। इत्युक्ते भवान् कीर्तेः यशसः आस्पदभूतः भव इति तात्पर्यम्। तर्हि प्रयत्नविशेषः तत्र न स्यात् इत्यस्य
कः अर्थः इत्युक्तौ मया विना इदं कर्म न सिद्ध्येत् इति बुद्धिर्मास्तु। यदि अहं न स्याम् तथापि भगवतः इदं कार्यं तु कथञ्चित् सम्पत्स्यते एव। तत्र कुर्वाणः अहम् इति मदीयोऽयम् अवसरः, मम इदं भाग्यम् इति स्यात् मनसि, तत्र ध्वनितं भवति। प्रयत्नविशेषः नास्ति, तत्र प्रयत्नस्तु क्रियते। यदि भवान् न स्यात् तथापि अन्येन भगवान् कारयेत् इति बुद्धिः स्यात्। तत्र गूढार्थदीपिकायाम् अस्मिन्नेव पदे मधुसूदन सरस्वती स्वामिनः इदं उदाहरन्ति। अर्जुनेन एते निर्जिताः इति सार्वलौकिक व्यपदेशास्पदं भव, कीर्तिं त्वं प्राप्नुहि, कार्यं तु मया कृतमस्ति, निमित्तमात्रं किञ्चित् कृत्वा महतीं कीर्तिं त्वं स्वीकुरु इति एवं धिया इत्युक्तम्। सप्तमः अयं मुख्यः अस्ति। पश्यन्तु, मोक्षमार्गे प्रवृत्तानां प्रायेण कर्मणि आग्रहः न स्यात्, यतः ते ध्यानं कुर्युः अथवा भगवन्नाम संकीर्तनं कुर्युः इति चिन्तयन्ति जनाः। किन्तु स्वयं भगवान् एव भक्तियोगे एव इमं पदं न्यवेशयत्। किमिति? दक्षः स्यात्, अनिकेतस्थिरमतिः, अनपेक्षशुचिर्दक्षः, उदासीनो गतव्यथः इत्यत्र दक्षः इति शब्दः अपि लक्षणत्वेन प्रोक्तः भक्तस्य। किं तत् तादृशं दाक्ष्यं किम् इत्युक्ते भगवत्पादाचार्याः वदन्ति, प्रत्युत्पन्नेषु कार्येषु सद्यः यथावत् प्रतिपत्तुं समर्थः। पुनः पठामि, प्रत्युत्पन्नेषु कार्येषु इत्युक्ते यदा यत् कार्यम् आगतं तत्र सद्यः इत्युक्ते झटिति अविलम्बेन यथावत् प्रतिपत्तुं समर्थः, यथावत् यथा योग्यं प्रतिपत्तुं ज्ञातुं कर्तुं च समर्थः। तत् गूढार्थदीपिकायां मधुसूदन सरस्वतीभिः सम्यक् तस्यैव विशदीकरणं कृतम्। उपस्थितेषु ज्ञातव्येषु कर्तव्येषु च सद्यः एव ज्ञातुं कर्तुं च समर्थः इत्यर्थः। इदं पश्यन्तु, मम समयः कियान् अस्ति? अधुना पश्यन्तु, कश्चन विशेषविचारः विद्यते। एतावत्पर्यन्तम् एतदुक्तम्, अभ्युदयार्थिना कथं कर्म करणीयम् इत्युक्तम्। अधुना प्रश्नः स्यात्, किं कर्म करणीयम् इति। अहं कर्मयोगम् अनुष्ठातुम् इच्छामि, मया कीदृशं कर्म करणीयम् इति यदि प्रश्नः स्यात्,
भगवद्गीतायाम् 18 अध्याये उच्यते सात्विकं कर्म ज्ञातुम् इच्छामः। नियतं संगरहितं अरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत् तत् सात्विकम् उच्यते इत्युक्तं भगवता। तत्र प्रतिपदम् आलोच्यम्। नियतं, नियतं नाम नित्यम् इति भगवत्पादाः। रामानुजाचार्यैः उच्यते सर्ववर्णाश्रमोचितम् एव नियतम्। संगरहितम् आसक्तिवर्जितम् इति भगवत्पादाः। कर्तृत्वादिसंगरहितम् इति रामानुजाः। अरागद्वेषतः कृतम्, रागद्वेषप्रयुक्तेन इत्युक्ते रागप्रयुक्तेन द्वेषप्रयुक्तेन च कृतं रागद्वेषतः कृतं। तद्विपरीतम् अरागद्वेषतः कृतम् इत्युक्ते रागेण न कुर्यात् द्वेषेणापि न कुर्यात् इति आगतम्। रागो नाम श्लोकः विद्यते। रागः इति कः इत्युक्ते सः गुणद्रविणतस्करः इति उच्यते। अतः इदं रागं द्वेषं च परित्यज्य कुर्यात्। तत्र रामानुजाचार्याः वदन्ति कीर्तिरागाद् अकीर्तिद्वेषात् च न कृतम्। तात्पर्यं किम्? अदम्भेन कृतम् इत्यर्थः। दम्भः नास्ति इत्यर्थः। अफलप्रेप्सुना, अफलप्रेप्सुना इत्युक्ते फलं प्रेप्सति इति फलप्रेप्सुः, फलतृष्णः। तद्विपरीतेन अफलप्रेप्सुना कर्त्रा कृतं कर्म यत् तत् सात्विकम् उच्यते। रामानुजाचार्याः वदन्ति अफलाभिसन्धिना इत्युक्ते फलाभिसन्धिरहितेन कार्यम् इत्येव कृतं यत् कर्म तत् सात्विकम् उच्यते। तर्हि किं किम् आयातं? प्राधान्येन चत्वारि लक्षणानि सात्विककर्मणः। तद् नित्यं कर्म इत्युक्ते तत्तद् वर्णाश्रमोचितं कर्म, संगरहितं कर्म, आसक्तिवर्जितं कर्म, अरागद्वेषतः कृतं कर्म, अपि च अफलप्रेप्सुना यदा कृतं भवति तदेव कर्म सात्विकं कर्म इत्युच्यते। अधुना तर्हि राजसं कर्म किम् इति ज्ञातव्यम्। अस्माकं व्यावर्तनपूर्वकम् एव बुद्धिः सामान्यतः अर्थं गृह्णाति। केवलं लक्षणं कीर्त्यते चेत् अथवा विधिमुखेनैव उच्यते चेत् क्वचित् बुद्धिं नारोहति तत्त्वम्। वयमिदं वेदेषु पश्यामः, उपनिषत्सु पश्यामः, सर्वत्र पश्यामः, शास्त्रेषु अयं क्रमः। अतएव व्याकरणशास्त्रं नाम किम् इत्युक्ते असाधुशब्दव्यावर्तनपूर्वकं साधुशब्दज्ञानबोधकं शास्त्रम् इति एवम् उच्यते। सर्वत्र इदम् अस्ति। इत्युक्ते कुतः व्यावर्तनं भवेदित्यपि मनसि स्यात्। अतएव पश्यन्तु तैत्तिरीयोपनिषदि श्रद्धया देयम् इत्युक्त्वा अश्रद्धया अदेयम् इत्यपि उक्तम्। मनः आत्मनि एव स्थापनीयम् इत्युक्त्वा न किञ्चिदपि चिन्तयेत् इत्यपि उच्यते। इति सर्वत्र वयम् इदं पश्यामः। अतः सात्विकं कर्म इदमिति ज्ञाते सति वर्जनीयं कर्म किम् इत्येतदपि ज्ञातव्यम्। यत्तु कामेप्सुना कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम्। राजसं कर्म किम् इत्युक्ते कामेप्सुना इत्युक्ते कर्म फलप्रेप्सुना इत्यर्थः। साहंकारेण, साहंकारेण इति इदं न तत्त्वज्ञानापेक्षया वचनं। किं तर्हि?
ततः पूर्वतनदशायाम् इदं भवति। तदुच्यते भगवत्पादैः लोके अनात्मविद् अपि श्रोत्रियः निरहङ्कारः उच्यते। लोके वयं सामान्यमपि जनम् अयं निरहङ्कारः जनः इति वदामः। तस्मात् तदपेक्ष्यैव इत्युक्ते लोकरूढिम् अपेक्ष्यैव साहङ्कारेण वा इत्युक्तम्। कर्तृत्वाभिमानयुक्तेन, साहङ्कारेण इत्युक्ते कर्तृत्वाभिमानयुक्तेन क्रियते बहुलायासं कर्त्रा महता आयासेन निर्वर्त्यते तत्कर्म राजसम् उदाहृतम्। कः अर्थः अस्य? रामानुजाचार्याः स्पष्टं वदन्ति तत् बहुलायासम् इदं कर्म मया एव क्रियते इति एवं रूपाभिमानयुक्तेन यत् कर्म क्रियते तद् राजसम् इत्यर्थः। किं तात्पर्यमस्य? इदं कर्म अन्येन केनापि कर्तुं न शक्यते, एतादृशं परिश्रमपूर्णं कर्म अहमेव कर्तुं प्रभवामि इति धीः न स्यात्। यदि स्यात् तद् राजसं कर्म। तामसिकं कर्म किम्? अनुबन्धं क्षयं हिंसाम् अनपेक्ष्य च पौरुषं मोहादारभ्यते कर्म यत्तत् तामसमुच्यते। अनुबन्धम् इत्युक्ते पश्चात् यद् भवति तत् पश्चाद्भावी यद् वस्तु सः अनुबन्धः उच्यते। तं च अनुबन्धम् इत्युक्ते रामानुजाचार्यः वदति कृते कर्मणि अनुबध्यमानं दुःखम् अनुबन्धः। इदं पुनः विचार्यमिदम्। अनुबन्धः इति कः इत्युक्ते दुःखम् इत्युक्तम् आचार्येण। कथं भवति? सुखमपि भवति खलु भोः। कर्मणि कस्मिंश्चित् कर्मणि कृते सति सुखं वा दुःखं वा मिश्रं वा फलं भवितुमर्हति यदा, तर्हि दुःखं कुतः उच्यते? सुखमपि वक्तव्यमासीत् तेन। अतः भगवत्पादाचार्याः तु कुशलतया केवलम् अनु पश्चात् बध्यते प्राप्यते यत् इति उक्तवन्तः। तत्र उभय सर्वस्यापि अर्थस्य अन्तर्भावः भवितुमर्हति। रामानुजाचार्यास्तु कृते कर्मणि अनुबध्यमानं दुःखम् अनुबन्धः इत्युक्तवन्तः। कथम् इत्युक्तौ वयमत्र योगशास्त्रं किञ्चित् पश्यामः चेत् तत्र उत्तरं प्राप्यते। योगशास्त्रे द्वितीयपादे किञ्चन सूत्रं विद्यते। परिणामतापसंस्कार दुःखैः गुणवृत्तिविरोधाच्च दुःखमेव सर्वं विवेकिनः इति। सर्वमपि योगिनः दृष्ट्या दुःखमेव भवति इति उक्तम्। इदं सर्वं युवजनाः शृण्वन्ति चेत् तेभ्यः इदं न रोचेत अपि। इत्युक्ते सर्वं कुत्र दुःखम् अस्ति, बहु सुखं प्राप्यते लोके इति वदेयुः ते। तत्र आचार्याः व्यासभाष्ये तत्र लिखन्ति अक्षिपात्रकल्पो हि विद्वान्। अन्यः जनः, वङ्गभाषया कश्चन शब्दः उच्यते माथा मोटा इति उच्यते। तादृशाः एव वयं प्रायेण। किन्तु ये ज्ञानिनः भवन्ति तेषां सुखमपि दुःखमेव। कथं? ते अक्षिपात्रं यथा सूक्ष्मं वस्तु अपि गृह्णाति। चिन्तयन्तु, ऊर्णनाभिः यः अस्ति तस्य तन्तुः अत्यन्तं सूक्ष्मः। सः यदि अक्षिपात्रे आयाति तदा पीडां जनयति। हस्ते तस्य स्पर्शः न अभिज्ञायते अपि। तथा अस्माकं लोके विद्यमानं सुखं भाति, मुमुक्षोः तु तद्दुःखं भायात्। अतः सम्यगेव उक्तं तैः कृते कर्मणि अनुबध्यमानं दुःखम् अनुबन्धः। क्षयं यस्मिन् कर्मणि क्रियमाणे शक्तिक्षयः अर्थक्षयो वा स्यात् तं क्षयम् अनपेक्ष्य इत्यत्र अन्वयः। कर्मणि क्रियमाणे अर्थविनाशः तं विनाशम् अनपेक्ष्य। हिंसां प्राणिबाधां प्रसिद्धः अयमर्थः। अनपेक्ष्य च तत्र पाठभेदः अस्ति। रामानुजाचार्यैः अनवेक्ष्य इति स्वीक्रियते,
भगवत्पादाचार्यैः अनपेक्ष इत्येव व्याख्यातम्। अनपेक्ष्य च पौरुषम् इत्युक्ते एतस्य परिगणनम् अकृत्वा इत्यर्थः। पुरुषकारम् इत्युक्ते उद्यमः। पुरुषकारं शक्नोमि इदं कर्म समापयितुम् इत्येवम् आत्मसामर्थ्यम् अविगणय्य यः प्रवर्तते तादृशं कर्म तामसिकं कर्म। पौरुषम् आत्मनः कर्म समापन सामर्थ्यं नैयायिकाः अपि वदन्ति इदं कर्म मया कर्तुं शक्यम्, इदं मम इष्टसाधनम्, इदं मम कृतिसाध्यम्, अनेन मम फलसिद्धिर्भवति इत्यादि बुद्धिः प्रत्येकं कर्मणि प्रवर्तते। अतः ततः परमेव चेष्टा भवति खलु। अनपेक्ष्य च पौरुषम्। अनपेक्ष्य इत्येतानि अनुबन्धादीनि अनपेक्ष्य पौरुषान्तानि यानि उक्तानि तानि अविमृश्य करोति यदा तत्कर्म तामसिकम्। मोहादारभ्यते तत् इत्युक्ते मोहाद् अविवेकतः आरभ्यते कर्म यत् तत् तामसं तमो निर्वृत्तम् उच्यते। मोहाद् इत्युक्ते परमपुरुषकर्तृत्वात् ज्ञानात् यत् कर्म आरभ्यते क्रियते तत् तामसम् उच्यते इति रामानुजाः। अधुना कर्ता कीदृशः भवेत् इत्यपि ज्ञातव्यं। कर्मयोगं ये आचरितुम् इच्छन्ति सामाजिके जीवने इत्युक्ते प्रत्यहं क्रियमाणे कर्मणि कर्मयोगम् अनुष्ठातुं ये इच्छन्ति ते इमान् विचारान् मनसि स्थापयेयुः। सात्विकः कर्ता कीदृशः इति उच्यते। वयमपि कर्तारः एव। वयमपि प्रतिमुहूर्तं किञ्चन कर्म अविरतं कुर्मः, किन्तु किं वयं सर्वदा सात्विक कर्तृरूपेण भवामः इति परिशीलनीयं भवति। लक्षणानि उक्तानि। मुक्तसङ्गो न हंवादी धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते। मुक्तसङ्गः, मुक्तः परित्यक्तः सङ्गः येन सः मुक्तसङ्गः फलसङ्गरहितः। अनहंवादी न अहंवदनशीलः। भगवत्पादाचार्याणां भाष्यं पश्यन्तु कथं भवति इति। शब्दे यः अर्थः सः प्रकाश्यते। मूले अनुक्तः कश्चन तैः प्रायेण नोच्यते, न उच्यते इत्येव वक्तव्यं। तैः कश्चन अर्थः उच्यते चेत् तत्र कश्चन मीमांसा न्यायः वा प्रवृत्तः स्यात्, अथवा व्याकरणनियमानुसारं स्यात्, अथवा न्यायशास्त्रस्य युक्तिः भवेत्। भगवत्पादाचार्याणां वचसि सर्वेषां शास्त्राणां सुमधुरं समागमं पश्यामः वयं। यथा अत्र अहंवादी इत्यर्थः। अहंवादी इत्युक्ते अहङ्कारं यः करोति, किन्तु आचार्याः तथा अनुक्त्वा न अहंवदनशीलः इति शीलशब्दं योजितवन्तः। कुतः? तत्र ताच्छिल्यार्थे निनिः। सुप्यजातौ निनिस्ताच्छिल्ये इति ताच्छिल्यार्थे अयं निनिः प्रोक्तः प्रत्ययः पाणिनिना। अतः आचार्यैः व्याख्यातम् अहं वदनशीलः यः न सः अनहंवादी। रामानुजाचार्यैः कर्तृत्वाभिमानरहितः इत्युक्तम्। धृत्युत्साहसमन्वितः। धृतिः धारणम् उत्साहः उद्यमः। ताभ्यां समन्वितः संयुक्तः धृत्युत्साहसमन्वितः। धृतिः धारणम् इत्युक्तम्। धारणं कस्य धारणं? दशेन्द्रियाणां मनसः च यदा इमानि अवसन्नानि भवन्ति तदा अपि तानि अयं धर्तुं समर्थः। कार्यसमाप्तिं यावत् स्वेन्द्रियाणि मनः च यः धर्तुं समर्थः सः धृतिमान् इति उच्यते। धृतिर्नाम सा। धृतिः धारणम् उत्साहः उद्यमः। उत्साहः इत्युक्ते उद्यमः। ताभ्यां समन्वितः संयुक्तः धृत्युत्साहसमन्वितः। अनन्तरम् आरब्धे कर्मणि यावत् कर्म परिसमाप्ति अवर्जनीय दुःखधारणं धृतिः इति रामानुजाः। उत्साहः उद्युक्तचेतस्त्वं ताभ्यां समन्वितः।
अस्माकं किं भवति एतादृशविचाराणां श्रवणसमये गभीरनिद्रा भवति, गाढनिद्रा प्राप्यते। यतः शब्दः अविरतं कर्णयोः पतति, अपि च संस्कृतशब्दश्रवणमात्रेण पवित्रतानुभवः। पवित्रतानुभवः इत्युक्ते विषयाद् वियोगः जायते आदौ। इदमेव यदि वयं वङ्गभाषया वदेम, आङ्ग्लभाषया वा, तदा जनाः वदेयुः इदं सम्यक् अस्ति, अस्माभिः इदं स्वीकरणीयम्। आचार्याः ज्ञानिनः उक्तवन्तः तद्वचः अस्मभ्यं न रोचते। सिद्धसिद्ध्योः निर्विकारः, सिद्धसिद्ध्योः क्रियमाणस्य कर्मणः फलसिद्धौ असिद्धौ च सिद्धसिद्ध्योः निर्विकारः इत्युक्ते केवलं शास्त्रप्रमाणेन प्रयुक्तः न फलरागादिना यः सः निर्विकारः उच्यते। एवं भूतः कर्ता यः सः सात्विकः उच्यते। रामानुजाः वदन्ति युद्धादौ कर्मणि तदुपकरणभूतद्रव्यार्जनादिषु च सिद्धसिद्ध्योः अविकृतचित्तः कर्ता सात्विकः इति उच्यते। राजसिकः कर्ता, कः अयं राजसिकः कर्ता? रागी कर्मफलप्रेप्सुर्लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः। रागी, रागः अस्य अस्ति इति रागी। रामानुजाः वदन्ति यशोर्थी। रागः महान् शत्रुः इत्येव परिगण्यते खलु। रागो नाम मनश्शल्यं गुणद्रविणतस्करः राहुर्विद्याशशाङ्कस्य तपोवनहुताशनः इति रागस्य लक्षणं कीर्तितं कस्मिंश्चित् सुभाषिते। सत्यं वचः सुभाषितेषु अस्मत्पूर्वजैः प्रकाश्यते स्म, तथा इदमपि। रागो नाम मनश्शल्यं गुणद्रविणतस्करः राहुर्विद्याशशाङ्कस्य तपोवनहुताशनः, अतः सः वर्जनीयः। कर्मफलप्रेप्सुः, कर्मफलार्थी इत्यर्थः। लुब्धः परद्रव्येषु सञ्जाततृष्णः तीर्थादौ स्वद्रव्यापरित्यागी वा। लुब्धः, लुब्धः कः जनः इत्युक्तौ शङ्कराचार्य भाष्यमिदं परद्रव्येषु सञ्जाततृष्णः एव लुब्धः इति एकः अर्थः। अथवा तीर्थक्षेत्रादिषु स्वद्रव्य परित्यागं यः न करोति सः लुब्धः। सम्यक् अस्ति। इदं सर्वं यदि किञ्चित् विचार्येत, वस्तुतः वयं बहून् विषयान् अत्र पश्यन्तः स्मः। अत्र प्रत्येकं विषयः शोधप्रबन्धस्य विषयः भवितुम् अर्हति। इदं यदि आङ्ग्लभाषया उच्यते, here you find the spirituality, the psychology of spirituality इति उच्यते चेत् सर्वे जागृताः। संस्कृतेन उच्यते चेत् स्वापं गच्छन्ति। कर्मापेक्षित द्रव्यव्यय स्वभावरहितः लुब्धः इत्यर्थः। रामानुजाचार्यैः उक्तः अयम् अर्थः। हिंसात्मकः परपीडाकर स्वभावः, परान् पीडयित्वा तैः कर्म कुर्वाणः अपि अयम् इति रामानुजाचार्याणाम् अर्थः। रामानुजाचार्याः प्रायेण जनैः संव्यवहारसमये जनान् दृष्टवन्तः, एवमेवं करोति इति तैः अनुभूतम् अस्ति इति कृत्वा एवं लिखन्ति। परान् पीडयित्वा तैः कर्म कुर्वाणः यः भवति सः हिंसात्मकः। अशुचिः बाह्याभ्यन्तरशौचवर्जितः, कर्मापेक्षितशुद्धिरहितः। एतत् शुचित्वविषये इदं मनसि वयं स्मर्तुं शक्नुमः। कः शुचिः इत्युक्तौ किम् उत्तरं स्यात्? स्नानादिना यः शुचिः सः बहिः शुचिः भवेत्, ध्यानादिना यः शुचिः सः अन्तःशुचिः स्यात्। तत्र इतोपि किञ्चित् ज्ञातव्यम् अस्ति। यथा अस्माकं शास्त्रेषु श्लोकेषु इदं प्राप्यते, सन्तोषी ब्राह्मणः शुचिः। यः सन्तोषम्
आस्थाय जीवति सः शुचिः इति। ततोपि अधिकं पश्यामः वयं, यः निस्वार्थः स एव अत्यन्तं शुचिः इति उच्यते। किमर्थं? स्वार्थम् अत्यन्तं मलिनं, निस्वार्थः एव शुचिः इति श्रीमद्विवेकानन्दस्वामी चरणानाम् इदं वचनं। हर्षशोकान्वितः कर्ता, इष्टप्राप्तौ हर्षः, अनिष्टप्राप्तौ इष्टवियोगे च शोकः, ताभ्यां हर्षशोकाभ्याम् अन्वितः संयुक्तः, तस्यैव च कर्मणः सम्पत्तिविपत्तिभ्यां हर्षशोकौ स्याताम्, ताभ्यां संयुक्तो यः कर्ता सः राजसः परिकीर्तितः। रामानुजाचार्याः व्याख्यान्ति, युद्धादौ कर्मणि जयादि सिद्धि असिद्ध्योः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः। राजसिकः कर्तुः लक्षणम् आह भगवान्। अधुना ततः परं तामसिकः कर्ता कः इति उच्यते। अयुक्तः प्राकृतस्तब्धः शठो नैष्कृतिको लसः, विषादी दीर्घसूत्री च कर्ता तामस उच्यते। अयुक्तः न युक्तः इत्युक्ते असमाहितः। असमाहितः इत्युक्ते समाधानरहितः। समाधानरहितः इत्युक्ते क्षम्यतां, चित्तम् एकत्र यस्य न भवति, मनः एकत्र यस्य न तिष्ठति, सः समाधानरहितः। सः समाधानम् इत्युक्ते समन्ततः आदाय आधानम् एकत्र स्थापनम्। विवेकचूडामणौ इदम् उक्तं, सर्वदा स्थापनं बुद्धे शुद्धे ब्रह्मणि सर्वदा, तत् समाधानमित्युक्तं न तु चित्तस्य लालनं। तत् समाधानं स एव युक्तः। यः एवं युक्तः न सः अयुक्तः तामसिकः कर्ता। शास्त्रीय कर्म अयोग्यः विकर्मस्थः इति रामानुजाचार्याः। प्राकृतः अत्यन्ता संस्कृत बुद्धिः बालसमः इति भगवत्पादाचार्याणाम् इदं वचनं। प्राकृतः जनः वयं वदामः, वेदान्तपाठावसरे तु वारं वारम् आगच्छति इदं प्राकृतबुद्धित्वात्। संस्कृतबुद्धिः एव तत्त्वं ग्रहीतुं समर्थः भवति। अयं तु प्राकृतजनः प्राकृतबुद्धिः। तस्य कः अर्थः? अत्रोक्तम् अत्यन्त असंस्कृतबुद्धिः इत्युक्तम्। पुनः प्राकृतः इति शब्दः कथम् आयातः इत्युक्ते, तत्र भवः इति तद्धितप्रत्ययः। प्रकृतेः भवः प्राकृतः। कः स्वभावः? प्रकृतिः का? त्रिगुणमयी। अस्याः प्रकृतेः यद्यद् भवति स च पदार्थः प्राकृतः भवति। तत्र रममाणः जनः प्राकृतः भवति। यः संस्कृतः भवेत् इत्युक्ते कथं संस्कृतः स्यात्? संस्कृतपठनेन न भवति। संस्कृतं पठित्वापि असंस्कृताः जीवन्ति जनाः। संस्कृतपठनेन न भवति। भगवत्पादाचार्यैः उच्यते, आचार्यागमोपदेशैः इत्युक्ते शास्त्रोपदेशानुसारेण जीवति यः, आचार्यवचनानुसारेण जीवति यः। शङ्कराचार्यस्य इदं वैशिष्ट्यम्। उभयं सर्वदा वदन्ति ते। अनुपश्यति इत्युक्ते आचार्यागमोपदेशम् अनुपश्यति इत्येव तेषां भाष्यम्। अतः अत्र संस्कृतबुद्धिः यः भवति तद्भिन्नः। अत्यन्त असंस्कृतबुद्धिः बालसमः प्राकृतः। अनधिगतविद्यः इति रामानुजाः। स्तब्धः दण्डवत् न नमति कस्मैचित्। बहु सम्यक् अस्ति। इदम् अस्माकमेव अथवा अस्मानेव दृष्ट्वा आचार्याः लिखितवन्तः वा इति भाति। स्तब्धः जनः कः इत्युक्ते, वयं मार्गे गच्छन्तः कश्चन विद्वान् पुरतः आगच्छति चेत् वयम् आदौ प्रणामं कर्तुं न इच्छामः। सः करोतु, अनन्तरम् अहं पश्यामि इति चिन्तयामः। एवं खलु?
अतएव रामस्य पुरुषोत्तमलक्षणेषु महर्षिणा वाल्मीकिना आदौ इदमुच्यते स तु नित्यः प्रशान्तात्मा मृदुपूर्वं च भाषते। मृदुपूर्वं भाषते सः रामः। कश्चन जनः आगच्छति चेत् कुशलं वा इति रामः भगवान् रामः आदौ पृच्छति। तद् न कुर्मः वयम्, अतः वयं स्तब्धाः। तत्र आचार्यः सम्यक् भाष्यं लिखितवान्, दण्डवत् न नमति कस्मैचित् अनारम्भशीलः इत्यर्थः। षठः मायावी शक्तिगूहनकारी इत्यर्थः। मायावी इत्युक्ते वेदिकायां स्थित्वा किञ्चन पदार्थं हठात् दर्शयति सः नोक्तः। आत्मनः या शक्तिः तां शक्तिं सः आवृत्य अन्यथा प्रदर्शयति आत्मानं बहिः। शक्तिगूहनकारी इत्युक्तम् आचार्यैः। अभिचारादिकर्म रुचिः अयं षठः इति रामानुजाचार्याः। नैष्कृतिकः इत्युक्ते परविभेदनपरः। वञ्चनपरः इति रामानुजाः। अलसः अप्रवृत्तिशीलः कर्तव्येषु। तामसिककर्तुः लक्षणमिदं। वयं यदि सत्यसत्यम् इच्छामः कर्मयोगम् आचरामः इति अस्माभिः इयम् आवलिः पुरतः स्थापनीया। अत्र वयम् अस्मिन् मुहूर्ते कुत्र स्मः इति अङ्कनीयम्। तदा प्रायेण अस्माभिः अनुभूयते वयं तामसिककर्तुः क्षेत्रे भवामः, क्वचित् राजसिककर्तुक्षेत्रपर्यन्तं गच्छामः। सात्विककर्तुः लक्षणं तु बहु अल्पतया भाति अस्मासु। इदं ज्ञानमादौ स्यात्, अहम् अत्र अस्मि इति। तदा एव उन्नत्यर्थं सः प्रयतितुं शक्नुयात्। अलसः अप्रवृत्तिशीलः कर्तव्येषु आरब्धेषु अपि कर्मसु मन्दप्रवृत्तिः। विषादी विषादवान् सर्वदा अवसन्नस्वभावः अतिमात्रावसादशीलः विषादी। इदं छात्राः अवश्यम् इदं सर्वेपि जानन्तु छात्राः। किमर्थम् इत्युक्ते अयं तामसः कर्ता इति उच्यते। विषादः डिप्रेशन् न स्यात्। विषादवान् सर्वदा अवसन्नस्वभावः इति उच्यते। दीर्घसूत्री च कर्तव्यानां दीर्घप्रसारणः इत्युक्ते सर्वदा मन्दस्वभावः। यत् अद्य श्वः वा कर्तव्यं तत् मासेनापि न करोति। यश्च एवं भूतः सः कर्ता तामसः इति उच्यते। भगवत्पाद शंकराचार्यस्य वचनमिदं। किमिति? यत् अद्य श्वः वा कर्तव्यं तत् मासेनापि न करोति। यश्च एवं भूतः सः कर्ता तामसः इति उच्यते। अभिचारादिक रामानुजाचार्यः तु भिन्नमर्थं वदति। अभिचारादिकर्म कुर्वन् परेषु दीर्घकालवर्ति अनर्थपर्यायालोचनशीलः एवं भूतः यः कर्ता सः तामसः इत्यर्थः। मोक्षोपायेषु कर्मयोगस्य वैशिष्ट्यम् इति अग्रे आगतं। मन्ये ये श्रोतारस्सन्ति तेषां किं जामिता भवति वा न ज्ञायते, अतः किञ्चित् भिन्नक्रमेण गच्छामः इति चिन्तयामः। अयं विचारः इतोपि अस्ति तत्र। वस्तुतः अस्माभिः एकः एव विचारः तर्हि अग्रे गन्तुं शक्यते, किन्तु स्वीकर्तुं न प्रभवन्ति। मया तु किञ्चित् तेषां किं वदामः अनुकम्पया वक्तव्यं खलु। शिरसि आघातवत् यदि वचांसि पतेयुः तथा न स्यात्। किञ्चित् वयं मध्ये कथां कुर्मः, इत्युक्ते कथां वदामः। सर्वेषां तत् रोचकं भवति। आबालवृद्धं कथा सर्वदा एव सम्यगेव भवति। का कथा इत्युक्ते श्रीमद्विवेकानन्दस्वामिनः पाश्चात्यराष्ट्रेषु यदा वेदान्तस्य प्रसारं कुर्वन्तः आसन्, इत्युक्ते वेदान्तः नाम कः? उपनिषद्, भगवद्गीता।
ब्रह्मसूत्रं च उपनिषत् तत्त्वानां बोधनं कुर्वन्तः आसन् तदा ते कर्मयोग विषये भाषणानि कृतवन्तः। तानि भाषणानि एकत्र कृतानि एकग्रन्थरूपेण सम्प्रति लभ्यते कर्मयोगः इति तस्य नाम। तत्र एका कथा अस्ति। प्रश्नः आगतः। कः प्रश्नः इत्युक्ते मया किं कर्म करणीयम्, अहम् अत्यन्तं श्रेष्ठः भवितुम् इच्छामि इत्युक्ते सर्वस्य जनस्य मनसि इदं भवत्येव। अत्र वयम् एतावन्तः स्मः चेत् प्रत्येकं चिन्तयति अन्येषाम् अपेक्षया अहं कथम् उत्तमः स्याम्। नायं दोषः, अयं दोषः नास्ति। अत एव भगवत्पादाचार्याः कठोपनिषदि प्रथमवल्याः भाष्ये वदन्ति सर्वो हि उपर्युपर्येव बुभूषति लोकः। सर्वो हि उपर्युपरि एव बुभूषति, बुभूषति भवितुमिच्छति लोकः। अयम् उत्तमस्वभावः, सः भवेत्, तादृशप्रवृत्तिः सा स्यात् एव। तर्हि प्रश्नः स्यात् अहं किं कुर्याम्, किं कर्म च करोमि चेत् अत्यन्तम् उत्तमः भवेत्। तस्य उत्तरं किं भवन्तः वदन्तु। किं भवितुमर्हति? शीघ्रं वदन्तु, एकनिमेषं वयं तत् श्रुत्वा अग्रे अहं गच्छामि। वदन्तु। एवम् एवम्, अस्तु अस्तु, समयस्य हानिर्मास्तु, वयं गृहे गच्छामः। तत्र उत्तरम् इदं, स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः। भवता अन्यत् किमपि करणीयं नास्ति। भवतः यद् कर्म तद् यदि श्रद्धया क्रियते तेनैव सर्वं प्राप्यते। भवान् किम् इच्छति? यशः, प्रसिद्धिमिच्छति, धनमिच्छति, अथवा जनबलम् इच्छति, यदेव भवतु नाम। एवमेव इत्युक्ते स्वकर्म स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः। किन्तु विवेकानन्दस्वामिनः तत्र राष्ट्रे भाषमाणाः स्वे स्वे कर्मण्यभिरतः इति श्लोकं पठन्ति चेत् न कोऽपि गृह्णाति। अतः ते किं कृतवन्तः? कथां श्रावितवन्तः। कश्चन यदि चिन्तयति अहं वेदान्तं वर्गे अध्यापयामि छात्रान्, अतः अहं तदपेक्षया उत्तमः। अस्माकं विश्वविद्यालये जनाः सन्ति ये प्रकोष्ठं परिष्कुर्वन्ति, तेषाम् इदं कर्म इत्युक्ते सम्मार्जन्यादिकम् आनीय नीचैः प्रकोष्ठं परिष्कुर्वन्ति, वस्त्रेण परिमार्जयन्ति कुर्वन्ति। अहं तं पश्यामि, चिन्तयामि च, कीदृशः अयं जनः, निकृष्टं कर्म, वयं वेदान्तं बोधयामः इति यदि वयं चिन्तयामः, अधुना कः श्रेष्ठः? यतो हि वेदान्तं बोधयति इति कृत्वा अयं जनः श्रेष्ठः, अयं च मलिनं कर्म करोति इति कृत्वा स निकृष्टः इति भवितुमर्हति वा? ते न भवति। वेदान्तं बोधयन्नपि जनः अयं नीचः पुरुषः भवितुमर्हति। आपाततः मलिनं कर्म कुर्वाणः अपि मनसा ज्ञानी भवितुमर्हति। तादृशकथाः उपनिषत्सु सन्ति। जानश्रुतिरैक्वः इत्यादि सन्ति। धर्मव्याधः, स्वामिपादैः इयमपि कथा उक्ता, अत्रैव आगच्छति तत्। तर्हि श्रीमद्विवेकानन्दस्वामिनः तत्र इमां कथां श्रावितवन्तः। कश्चन तपस्वी अरण्ये वसति, तस्य नाम कौशिकः। सः ब्रह्मचारी तपस्वी। सः कस्मिंश्चित् कञ्चन ग्रामं गतवान्। तत्र गृहे या गृहिणी अस्ति सा तं दृष्टवती। अयं कश्चन वटुः न, तपस्वी अस्ति, आगतः, भिक्षा देया। किन्तु सा भिक्षाम् अदत्त्वा तं दृष्ट्वा हस्तसङ्केतं कृत्वा अन्तः गतवती। किमर्थं? पतिसेवार्थं। सा पतिसेवार्थं गतवती। अयं तत्र ज्वलन् ब्राह्मणः, अयं तपः अस्ति खलु,
सः अस्ति। इयं पतिशुश्रूषां समाप्य आगतवती, तदा सः क्रोधेन मुक्ति। किम् अवमन्यसे मां, ब्राह्मणान् उपचरितुं न जानासि इत्यादि इत्यादि वदति। इयं गृहिणी वदति, अहं जानामि भोः, त्वया अरण्ये सः बलाका पक्षी यथा दग्धः तथा मां दग्धुं न प्रभवति भवान्। इदं कण्ठतः नोक्तवती, अयं भावः। इदम् अत्र अस्ति, पश्यामः। साक्षात् व्यासस्य वचनमेव पश्यामः, बहु सम्यक् अस्ति तत्। किञ्चित् रोचकं स्यात्। श्रीमद् विवेकानंद स्वामी चरणैः प्रत्येकं जनः स्वस्वक्षेत्रे महान् इत्येतत् कर्मयोग भाषणेषु प्रतिपादितं। तत्र अन्या काचित् कथा उक्ता। ततः पूर्वम् अथवा ततः भिन्नमिदं कश्चन प्रसङ्गः, यत्र स्वस्वकर्म कुर्वाणः अपि संसिद्धिं प्राप्नोति इत्यत्र महाभारतस्य कथा श्राविता तैः। वयं मूलमहाभारतादेव श्लोकान् पश्यामः व्यासमहर्षेः। सा गृहिणी या आसीत्, सा कीदृशी आसीत्? एवम् आसीत्, कर्मणा मनसा वाचा नान्यचित्ताभ्यगात् पतिं तं सर्वभावोपगता पतिशुश्रूषणे रता। सा ब्राह्मणं तदा दृष्ट्वा संस्थितं भैक्ष्यकाङ्क्षिणं कुर्वती पतिशुश्रूषां सस्माराथ शुभेक्षणा। मध्ये मध्ये केचन श्लोकाः परित्यक्ताः सन्ति, एवम् आनुपूर्वी नास्ति। व्रीडिता सा भवत्साध्वी तदा भरतसत्तमा भिक्षामादाय विप्राय निर्जगाम यशस्विनी। तं दृष्ट्वा पतिशुश्रूषार्थं गता सा। अनन्तरं सस्मार, स्मृतवती, अयं बहिः द्वारे तिष्ठति कश्चन जनः तपस्वी। व्रीडिता, यतोहि अयमपि उपचार्यः एव, तस्यापि उपचारः कर्तव्य उपचर्यः एव। अतः व्रीडिता सा अभवत् साध्वी। तदा भरतसत्तमा इति संबोधनम्, इदं मार्कण्डेय ऋषेः वचनं युधिष्ठिरं प्रति। अतः भरतसत्तमा इति युधिष्ठिरं प्रति वचनं। भिक्षामादाय विप्राय निर्जगाम यशस्विनी। भिक्षामादाय बहिरागता अधुना। आगत्य यदा ददाति सा, तदा ब्राह्मणः, ततः पूर्वमेव ब्राह्मणः उवाच, किमिति? किमिदं भवति त्वं मां तिष्ठेत्युक्त्वा वराङ्गने उपरोधं कृतवती न विसर्जितवती असि न विसर्जितवत्यसि। आदौ मां भवती विसृज्यात्, अनन्तरं पतिम् उपचरेत्, किन्तु उपरोधं कृतवती, मम गमनं भवती प्रतिरुद्धवती। तद्वदति सः। किमिदं भवति त्वं मां तिष्ठेत्युक्त्वा वराङ्गने उपरोधं कृतवती न विसर्जितवत्यसि। मार्कण्डेय उवाच, ब्राह्मणं क्रोधसन्तप्तं ज्वलन्तमिव तेजसा दृष्ट्वा साध्वी मनुष्येन्द्र सान्त्वपूर्वं वचो ब्रवीत्। सा अत्यन्तं संस्कृता नारी आसीत्, अतः एव सान्त्वपूर्वं वचः उक्तवती। किमिति? क्षन्तुमर्हसि मे विद्वन् भर्ता मे दैवतं महत् स चापि क्षुधितः श्रान्तः प्राप्तः शुश्रूषितो मया। स चापि क्षुधितः श्रान्तः प्राप्तः यथा भवान्, किन्तु स एव मम परमं दैवतम्, अतः स एव शुश्रूषितः आदौ। ब्राह्मण उवाच, ब्राह्मणानगरीयांसः गरीयांस्ते पतिः कृतः गृहस्थधर्मे वर्तन्ति ब्राह्मणान् अवमन्यसे। त्वं तु गृहस्थधर्मे असि, कथं ब्राह्मणान् अवमन्यसे? आदौ येषाम् एव सेवा स्यात्। इन्द्रोऽप्येषां प्रणमते किं पुनर्मानवो भुवि। ब्राह्मणस्य इदं
दर्पयुक्तं वचनं पश्यन्तु इन्द्रोऽपि येषां ब्राह्मणानां प्रणमते किं पुनर्मानवो भुवि अवलिप्ते न जानासि वृद्धानां न श्रुतं त्वया ब्राह्मणा हि अग्निसदृशाः दहेयुः पृथिवीमपि इति तस्य कौशिकस्य तपस्विनः वचनमिदं। स्त्री उवाच, सा नारी गृहिणी वदति, नावजानाम्यहं विप्रान् देवैस्तुल्यान् मनस्विनः अपराधमिमं विप्रा क्षन्तुमर्हसि मे नघ अनघा हे अनघा त्वं मां क्षन्तुमर्हसि इति बहु नम्रस्वभावा सा आदौ भाषते। जानामि तेजो विप्राणां महाभाग्यं च धीमताम् अपेयः सागरः क्रोधात् कृतो हि लवणोदकः। महर्षेः क्रोधात् समस्त सागरः किं कृतः, लवणोदकः कृतः, अपेयः सञ्जातः, पातुम् अयोग्यः सञ्जातः इति अहमिदं सर्वं जानामि, अतः न अवमन्ये अहम्। तथैव दीप्ततपसां मुनीनां भावितात्मनां येषां क्रोधाग्निरद्यापि दण्डके नोपशाम्यति। कुत्र? दण्डकारण्ये अधुनापि तेषां क्रोधप्रभावः दृश्यते, न उपशाम्यति, इदमहं जानामि। ब्राह्मणानां परिभवात् वातापिः सुदुरात्मवान् अगस्त्यमृषिमासाद्य जीर्णः क्रूरो महासुरः। भवन्तः जानन्ति वातापिः इति कश्चन असुरः तम् अगस्त्यमहर्षिः भुक्तवान्, जीर्णीभूतः सः। यदि तेषां कोपः स्यात् एवं भवति इति अहं जानामि। बहुप्रभावाः श्रूयन्ते ब्राह्मणानां महात्मनां क्रोधः सुविपुलः ब्रह्मन् प्रसादश्च महात्मनाम्। इदमपि सा स्मारयति, सा नारी इमं ब्राह्मणं तपस्विनं स्मारयति, यथा क्रोधः सुमहान् ब्राह्मणानां तथा च प्रसादः अपि। ते न केवलं क्रूराः, ते अत्यन्तं प्रसन्नचेतसः अपि। अस्मिंस्त्वतिक्रमे ब्रह्मन् क्षन्तुमर्हसि मे नघ। अतिक्रमे इत्युक्ते अतिथि सत्कार विषये यः अतिक्रमः कृतः मया, अस्मिंस्तु अतिक्रमे ब्रह्मन्। ब्रह्मन् इत्युक्ते हे ब्राह्मण। ब्रह्म शब्दः ब्राह्मणवाची अपि। ब्रह्म शब्दस्य अर्थाः अनेके, ब्राह्मणवाची अपि। अस्मिंस्त्वतिक्रमे ब्रह्मन् क्षन्तुमर्हसि मे नघ। पतिशुश्रूषया धर्मो यः स मे रोचते द्विज। सा वदति, द्वयमपि धर्मपदम् आगतं मत्पुरतः, तपस्विनः ब्राह्मणस्य सत्कारः इति किञ्चन धर्मस्थानं, श्रान्तः यः प्राप्तः पतिः तस्य च सत्कारः इति च धर्मपदम्। उभयोः मध्ये किं कुर्यामहं, यतोहि अहं धर्मपत्नी अस्मि, मम तु इदमेव प्रधानं कर्म। पतिशुश्रूषया धर्मो यः स मे रोचते द्विज। दैवतेष्वपि सर्वेषु भर्ता मे दैवतं परम्। अविशेषेण तस्याहं कुर्यान् धर्मं द्विजोत्तमा। एतावदुक्त्वा सा अधुना तं प्रति एकं, सः अधुनापि प्रसन्नः न, क्रोधाग्निरूपेणैव तिष्ठन्नस्ति सः। अतः इयं किञ्चित् उपरि स्तरं गत्वा भाषते। शुश्रूषायाः फलं पश्य पत्युः ब्राह्मण यादृशं बलाका हि त्वया दग्धा गोष्ठात् तद्विदितं मया। अयं यत्र अरण्ये वृक्षस्य अधः उपविश्य तपः कुर्वाणः आसीत्, तत्र वृक्षच्छाकायां स्थिता बलाका सा किञ्चन मलिनं कृतवती तस्य उपरि। एवं किञ्चित् जातं। तेन सह यः तपसि आसीत् सः शिरः उन्नमय्य बलाकां दृष्टवान् क्रोधेन, यतोहि अयं विप्रः ब्रह्मचारी, तच्चक्षुषोः निर्गतेन तेजसा दग्धा बलाका। सः चिन्तितवान्,
अहं महात्मा इति कृत्वा ततः प्रस्थाय भिक्षार्थम् आगतः। आगत्य इमामपि पश्यति, बलाकां यथा दृष्टवान् तथा नारीं पश्यति क्रोधेन। इयं वदति अहं बलाका न, त्वं शान्तो भव, तथा सा तत् वदति। बलाका हि त्वया दग्धा रोषात् तद्विदितं मया। अनन्तरं बोधनं करोति, अधुना उपदिशति सा। क्रोधः शत्रुः शरीरस्थो मनुष्याणां द्विजोत्तम, यः क्रोधमोहौ त्यजति तं देवा ब्राह्मणं विदुः। अत्र अस्माभिः बिन्दवः स्थापिताः। किमर्थम् इत्युक्ते भवन्तः ये शोधं कर्तुम् इच्छन्ति इदं लिखित्वा स्थापयितुम् अर्हन्ति इमां संख्याम्। अत्र ब्राह्मणः कः इति केचन श्लोकाः सन्ति, श्लोकसमूहः कश्चन विद्यते। प्रतिश्लोकं तं देवा ब्राह्मणं विदुः, तं देवा ब्राह्मणं विदुः, तं देवा ब्राह्मणं विदुः इति तत्र बोधनं विद्यते। इयं च संख्या हरिदास सिद्धांत वागीश भट्टाचार्याणां संपादित ग्रन्थस्य संख्या। भेदः अस्ति, भाण्डर्कर् इत्यत्रापि विद्यते क्रिटिकल् एडिशन्, तत्र इयं संख्या नास्ति। मया तु इमे श्लोकाः वङ्गदेशीय हरिदास सिद्धांत वागीश भट्टाचार्याणां ग्रन्थात् स्वीकृता अस्ति। उत्तमाः इमे श्लोकाः। कः ब्राह्मणः इति स्पष्टतया अत्र उक्तः अस्ति। बहुधा दृश्यते धर्म, अन्ते इदं सर्वम् उक्त्वा अन्ते सा वदति, सा गृहिणी वदति, बहुधा दृश्यते धर्मः सूक्ष्मः एव द्विजोत्तमा। यथा गीता, वयमधुना कर्मयोगं खलु अनुशीलयन्तः स्मः, तत्र आगतमस्ति कर्मणोह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। तम एव विषयम् इयमपि वक्ति, बहुधा दृश्यते धर्मः सूक्ष्मः एव द्विजोत्तमा, भगवानपि धर्मज्ञः स्वाध्यायनिरतः शुचिः। अत्र भगवान् इत्युक्ते परमात्मा इत्यर्थः न, भगवान् इत्युक्ते भवान् इत्यर्थः। यतः वयं उपनिषत्सु शास्त्रेषु पश्यामः, ये तपस्विनः ब्राह्मणाः ते हे भगवन् इति सम्बोध्यन्ते, अतः भगवान् इत्युक्ते भवान् इत्यर्थः। भगवान् अपि धर्मज्ञः त्वम्, अपि च स्वाध्यायनिरतः शुचिः अस्ति, अतः तव इदं ज्ञातमेव स्यात्। किं ज्ञातं स्यात्? धर्मसूक्ष्मः बहुधा दृश्यते। न तु तत्त्वेन भगवन् धर्मं वेत्सीति मे मतिः। पश्यन्तु, सा कुतः आरब्धवती? क्षन्तव्या अहं, मम अयम् अतिक्रमः क्षन्तव्यः इति आरभ्य अस्य स्तब्धभावं दृष्ट्वा उपदिशन्ति, अन्ते आगत्य प्रमाणपत्रं ददाति, न तु तत्त्वेन भगवन् धर्मं वेत्सीति मे मतिः। धर्मं न जानासि इति अहं चिन्तयामि। कुतः एवम् उच्यते? सा वदति, यदि विप्र न जानीषे धर्मं परमकं द्विज, धर्मं व्याधं ततः पृच्छ गत्वा तु मिथिलां पुरीं। त्वं तु गृहिणीं प्रति आगतः, अत्र चेत् भवतः समाधानं न स्यात्, धर्मश्रवणेन समाधानं न स्यात्, त्वं धर्मव्याधं प्रति गच्छ। किमर्थं? सः इतोपि सामान्यजनदृष्ट्या इतोपि निकृष्टः, सः धर्मव्याधः सः। इयं तु अन्ततः गृहिणी आसीत्। धर्मव्याधः मांसं छिनत्ति, विक्रयणं करोति, छेत्ति, विक्रयणं करोति च। एतादृशपुरुषसमीपं गत्वा त्वं धर्मं जानीहि इति उक्तवती सा अन्ततो गत्वा। मातापितृभ्यां शुश्रूषुः सत्यवादी जितेन्द्रियः। अधुना एतावत् जातम्, एतस्य प्रभावः तस्य मनसः उपरि कः आसीत्? आदौ दर्पेण आगतः, अशान्तः सन् याचितवान् भिक्षाम्, अनन्तरं सा यदा ब्रूते तदा श्रुतवान्, अनन्तरम् इतोपि नम्रः जातः, अन्ततो गत्वा द्रवीभूतः सः।
तदत्र उच्यते मातापितृभ्यां शुश्रूषुः सत्यवादी जितेन्द्रियः मिथिलायां वसेद्व्याधः सते धर्मान् प्रवक्ष्यति। धर्मव्याधः कीदृशः इत्युक्ते पश्यन्तु, स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः इत्यस्य इदं निदर्शनं। मातापितृभ्यां शुश्रूषुः सः सत्यवादी जितेन्द्रियः मिथिलायां वसति सः धर्मान् सः प्रवक्ष्यति। तत्र गच्छस्व, गच्छस्व इति प्रयोगः न भवति, पाणिनीय व्याकरणे न भवति, किन्तु महाभारतीयं यद् वचनं तत्तु पाणिनेः प्राक्तनम्, अपि च पाणिनेः तु परिधिः बहु अल्पः। महाभारतस्य व्यासमहर्षेः च परिज्ञानं बहु विस्तृतम्, अतः तद् न अत्र घटते। तथा न प्रश्नः न करणीयः, आर्षप्रयोगः अयम् अथवा साधुप्रयोगः एव। तत्र गच्छस्व भद्रन्ते यथा कामन् द्विजोत्तमा। अधुना अन्ते पुनः सा वदति, पश्यन्तु भारतीय नारीणां संस्कृतिः कथम् इत्यत्र इदं निदर्शनम्। अत्युक्तमपि मे सर्वं क्षन्तुमर्हसि अनिन्दिता। संबोधनं पश्यन्तु, अनिन्दिता, अनघा, भगवन् इत्यादि शब्दैः सा ब्रूते। अत्युक्तमपि मे सर्वं क्षन्तुमर्हस्यनिन्दिता। स्त्रियो हि अवध्याः सर्वेषां ये धर्मम् अभिविन्दते। धर्मं ये अभिविन्दते तेषां स्त्रियः अवध्याः हि। यस्मात् अभिविन्दते इत्युक्ते इदं विदविचारणे इति धातुः, चतुर्धा अस्ति विदधातुः। रुधादिगणीयः अयं, विन्ते विन्दाते विन्दते इत्यादि रूपं। विन्दते इत्युक्ते चिन्तयन्ति, ये धर्मं परिशीलयन्ति इत्यर्थः। अधुना एतावत् जातम्। अनन्तरं ब्राह्मणः अधुना किं वदति इत्युक्ते सम्यक्तया चपेटाम् अनुभूतवान् सः। चपेटा इत्युक्ते वङ्गभाषायां चाटा इति उच्यते। गृहिण्याः वचः प्रहारं स्वीकृत्य अयम् अधुना किञ्चिन् नम्रः अयं किं वदति। ब्राह्मण उवाच, प्रीतोऽस्मि तव भद्रन्ते गतः क्रोधश्च शोभने। मम क्रोधो गतः। किमर्थम्? उपालम्भस्त्वया प्रोक्तः। उपालम्भः इत्युक्ते अधुना यद्वयं वदामः किञ्चित् स्कोल्डिङ्ग् इति वदामः, भर्त्सनपूर्वकं वचः अयं। प्रीतिरपि अस्ति, भर्त्सनमपि अस्ति। उपालम्भः इत्युक्ते प्रीतिरपि किञ्चित् भवति, किन्तु तत्र भर्त्सनमपि भवति। उपालम्भस्त्वया प्रोक्तो मम निःश्रेयसं परं। त्वया उक्तं वचः मम निःश्रेयससाधनभूतमस्ति। स्वस्ति तेस्तु गमिष्यामि साधयिष्यामि शोभने। अयं च प्रयोगः ज्ञातव्यः छात्रैः। अत्र विद्वांसः सन्ति, ते जानन्ति। साधयिष्यामि इति अयं शब्दः आपृच्छनसमये उच्यते। आपृच्छनम् इत्युक्ते विदाय निये जावा, ओखान থেকে বেরিয়ে যাওয়া, तद् साधयिष्यामि इति वदन्ति। आपृच्छनम् इत्युक्ते विदाय देवा। स्वस्ति तेस्तु गमिष्यामि साधयिष्यामि शोभने। मार्कण्डेय उवाच, इमां कथां श्रावयति युधिष्ठिराय मार्कण्डेय महर्षि। मध्ये तस्य वचनम् आगतं। तया विसृष्टो, विसृष्टो विदाय, विदाय होयेछे। तया विसृष्टो निर्गम्य स्वमेव भवनं ययो विनिन्दन् स स्वमात्मानम्। अधुना सः कुत्र अवतीर्णः? सः आत्मानं निन्दति, मया सम्यक् न कृतं, मया एवं न आचरणीयम् आसीत् इति निन्दन् आत्मानं कौशिको द्विजसत्तमः। अत्यन्तम् उत्तमः द्विजः अयम्, किन्तु तस्य अहङ्कारः यः उत्पन्नः स एकः दोषः। चिन्तयानश्च धर्मस्य सूक्ष्मां गतिम् अथ अब्रवीत् श्रद्धानेन वैभाव्यं गच्छामि मिथिलामहम्। इत्युक्ते मम अहङ्कारः मास्तु, मया श्रद्धानेन भाव्यम्, अतः अहं मिथिलां गच्छामि। सः भयङ्करः धर्मव्याधः सः, तथापि तत्सकाशात् धर्मम् अहं शिक्षे इति सः सङ्कल्पं कृतवान्। चिन्तयानश्च धर्मस्य सूक्ष्मां गतिमथा ब्रवीत्
श्रद्धानेन वैभाव्यं गच्छामि मिथिलामहम्। तत्र किं पश्यति सः? तदत्र मध्ये मध्ये श्लोकाः त्यक्ताः, केवलं कथाश्रावणार्थं यावन्तः अपेक्षिताः तावन्तः सङ्गृहीताः, किन्तु मूलं व्यासभारतं पठनीयं। भारते महर्षेः वचनानां पठनेनैव कश्चन पवित्रतायाः कश्चन अनुभवः भवति। बहु अतः इतिहासः इति उच्यते, कविकल्पना नास्ति। अस्माकं परम्परायां भारतं रामायणं च इतिहासौ, काव्यमपि अस्ति किन्तु इतिहासौ इमौ। अतः तत्र सत्यं भाति भगवतः वचांसि इमानि। तत्र एवं मार्गमाहिषमांसानि विक्रीणन्तं तपस्विनम् आकुलत्वाच्च क्रेतॄणाम् एकान्ते संस्थितो द्विजः। अयं द्विजः कौशिकः ब्राह्मणः किं कृतवान्? मिथिलां गत्वा ब्राह्मणान् पृष्ट्वा तत्र प्राप्तवान्। दूरे उपविष्टः अस्ति, स्थाणुमध्ये उपविष्टः अस्ति सः। स्थूणा इत्युक्ते पदार्थः, तस्य उपरि अयं व्याधः तस्य मध्ये उपविष्टः अस्ति। किं कुर्वन् अस्ति? मार्गमाहिषमांसानि इत्युक्ते मार्गे ये महिषाः भवन्ति तथार्थः न। मृगस्येदं मार्गं मांसम्, महिषस्येदं माहिषं मांसम्। मार्गमाहिषमांसानि विक्रीणन्तं तपस्विनम् आकुलत्वाच्च क्रेतॄणां। तत्र महान् सम्मर्दः भवति, कोलाहलः भवति, शब्दः रवः महान्। अयं किं कृतवान्? एकान्तं गत्वा किञ्चित् दूरे तत्र आसीनः, उपविष्टः। आकुलत्वाच्च क्रेतॄणाम् एकान्ते संस्थितो द्विजः। धर्मव्याधः किं करोति? सः ज्ञातवान् अयम् आगतः। तदुच्यते स तु ज्ञात्वा द्विजं प्राप्तं सहसा सम्भ्रमोत्थितः आजगाम यतो विप्रस्थित एकान्त आसने। धर्मव्याधः नम्रः विनम्रः सः ततः उत्थाय, ज्ञातवान् सः अयम् आगतः इति, ततः उत्थाय तस्य समीपम् आगतः स्वयमेव। व्याध उवाच अभिवादये त्वां भगवन् स्वागतं ते द्विजोत्तम। अहं व्याधो हि भद्रन्ते किं करोमि प्रसाधि माम्। अहं व्याधः अस्मि, ते भद्रमस्तु प्रसाधि इत्युक्ते प्रशासनं कुरु, आदेशं कुरु। अहं किं कुर्यां भवतः? किं करोमि प्रसाधि माम्। अनन्तरं सः स्वयमेव वदति, धर्मव्याधः स्वयमेव ब्रूते। किमिति? एकपत्न्या यदुक्तोऽसि गच्छत्वं मिथिलामिति जानाम्येतदहं सर्वं यदर्थं त्वमिहागतः। त्वं तया एकपत्न्या प्रेषितः खलु। एकपत्न्या इत्युक्ते एकः पतिः यस्याः सा, तत्र न इति भवति। कथं? पत्युर्नो यज्ञसंयोगे इति भवति। तर्हि एका पतिः यस्याः सा एकपत्नी, तया एकपत्न्या यदुक्तोऽसि गच्छत्वं मिथिलामिति जानाम्येतदहं सर्वं यदर्थं त्वमिहागतः। श्रुत्वा च तस्य तद्वाक्यम्। अधुना ब्राह्मणस्य दशा इतोपि हीना जाता। अयमपि प्रश्नात् पूर्वमेव भाषते। श्रुत्वा च तस्य तद्वाक्यं स विप्रो भृशविस्मितः द्वितीयमिदमाश्चर्यम् इत्यचिन्तयत द्विजः। स तु ज्ञात्वा द्विजं प्राप्तं सहसा सम्भ्रमोत्थितः। न, ततः परं तत्र अयं दोषः जातः। ततः परं मार्कण्डेयः उवाच कर्मैतद्वै न सदृशं भवतः प्रतिभाति मे अनुतप्ये भृशन्तात तव घोरेण कर्मणा। इदं मार्कण्डेयः न, मुद्रणदोषः अस्ति। इदं ब्राह्मणः उवाच। धर्मव्याधः किम् उक्तवान्? श्रुत्वा च तस्य तद्वाक्यं स विप्रो भृशविस्मितः द्वितीयमिदमाश्चर्यम् इति अचिन्तयत द्विजः इति मार्कण्डेयः कथाम् उक्तवान्।
तदा ब्राह्मणः वदति किमिति कर्मैतद्वै न सदृशं भवतः प्रतिभाति मे अनुतप्ये भृशन्तात तव घोरेण कर्मणा। पश्यन्तु, विद्यायाः अहङ्कारः न गच्छति, तपसः अपि यः अहङ्कारः भवति न गच्छति। अयम् आघातं प्राप्य अत्र आगतः, अधुना पुनः तस्य अहङ्कारः उत्थितः, सः चिन्तयति, सः बोध अधुना उपदिशति, सः धर्मव्याधम् उपविशति, ब्राह्मणः उपदिशति किमिति एतत् कर्म न भवतः सदृशम्। अहं चिन्तयामि भवान् एतादृशं नीचं कर्म किमर्थं करोति, भवान् किमर्थम् एवं नीचं कर्म करोति। कर्मैतद्वै न सदृशं भवतः प्रतिभाति मे अनुतप्ये, मम अनुतापः भवति भवतः दशां दृष्ट्वा। अनुतप्ये भृशन्तात तव घोरेण कर्मणा। व्याध उवाच, व्याधः वदति कुलोचितमिदं कर्म पितृपैतामहं मम वर्तमानस्य मे धर्मे स्वे मन्युं मा कृथा द्विज मन्युं मा कुरु। मन्युं मा कुरु, मन्यु इत्युक्ते क्रोधः अथवा जुगुप्सा। इमम् एतादृशभावं मा वह। किमर्थम्? इदं मम कुलोचितं कर्म। अनेन किं ज्ञातं भवति इत्युक्ते यस्य यद् कर्म तद् श्रद्धया क्रियते चेत् पर्याप्तं। तत् परित्यज्य अहं सर्वदा अन्यः यथा करोति तथा पूजां करोमि, अथवा कश्चन तपस्वी आसीत् पूर्वस्मिन् काले अहमपि आदिनं तपः करोमि, न भवति। अयं निद्रां करोति सः। उपविशन्तु ध्यानार्थं, ये ध्यानार्थम् उपविशन्ति ते कति निमेषान् यावत् ध्यायन्ति? एकनिमेषं, निमेषद्वयं। तृतीय निमेषे सः तृतीय अवस्थां गतः, जागृत् स्वप्न सुषुप्ति अवस्थां गतः। इदम् अस्माकं दशा एवम् अस्ति। अतः तद् न चिन्तनीयम्। स्वं स्वं कर्म यदि श्रद्धया क्रियते तदेव संसिद्धि साधनं स्यात्। तदुक्तं विधात्रा विहितं पूर्वं कर्म स्वम् अनुपालयन् प्रयत्नाच्च गुरुवृद्धौ शुश्रूषेहं द्विजोत्तम। अत्र शब्दप्रयोगं पश्यता। प्रयत्नाच्च गुरुवृद्धौ, वृद्धौ कौ? माता पितरौ। अयं धर्मव्याधः वदति मम मम धर्मः कः, मम कर्म किं? माता पितृसेवा एव मम कर्म। तौ च सम्प्रति कीदृशौ वृद्धौ स्तः। तयोः एव विशेषणं गुरु इति द्विवचने अस्ति। कथं? पञ्चगुरवः भवन्ति, पिता अपि गुरुः। हाँ, अपि च अन्यत्र अन्यस्मिन् श्लोके उच्यते माता एव प्रथमगुरुः। कठोपनिषद भाष्ये भगवत्पादैः त्रिभिः सम्बन्धं प्राप्तवान् तृणाचिकेतः इत्यत्र मात्रा आदौ श्रुतवान् इत्येव वचनं, पिता अनन्तरम्। अतः माता अपि गुरुः। अतः अत्र गुरु इति द्विवचनेन एकशेषं कृत्वा ब्रूते। अत्र एवं प्रयत्नाच्च गुरुवृद्धौ शुश्रूषेहं द्विजोत्तमा। सत्यं वदे नाभ्यसूये यथा शक्ति ददामि च देवतातिथिभृत्यानाम् अवशिष्टेन वर्तये। वर्तये इत्युक्ते मम भोजनादिकं सम्पादयामि। केन? देवतातिथिभृत्यानाम् अवशिष्टेन भागेन। यज्ञशिष्टामृतः सन्तः यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनम् इत्युक्तम्। यज्ञशिष्टाशी यः न भवति सः किं भुङ्क्ते? सः अघं भुङ्क्ते, पापं भुङ्क्ते इति गीतायाम्। तैर्दत्तान प्रदायैभ्यो यो भुङ्क्ते स्तेन एव सः इति उक्तम्। न कुत्सायाम्यहं किञ्चित् न गर्हे बलवत्तरम् इत्युक्ते कुत्सां न दर्शयामि। न गर्हे इत्युक्ते गर्हणं न करोमि।
कृतम् अन्वेति इदं पश्यन्तु सम्यक् अस्ति कृतम् अन्वेति कर्तारं पुरा कर्म द्विजोत्तम यद्यद् कृतम् अस्माभिः तद् अस्मान् एव अन्वेति न त्यजति वक्तुं बहुविधं शक्यं धर्माधर्मेषु कर्मसु स्वकर्म निरतो यो हि स यशः प्राप्नुयान् महत् अयमपि तदेव वक्ति स्वकर्म निरतो यो हि स यशः प्राप्नुयान् महत् इति एतावदुक्त्वा अहं मध्यतनं यदस्ति तदत्रैव दत्वा गच्छामि ये इच्छन्ति स्वीकर्तुम् अर्हन्ति स्लाइड् अत्र भवति मध्यतनम् अधुना न उच्यते अन्तिमशान्तिपाठं कुर्मः ततः पूर्वम् अनेन किं ज्ञायते इति संक्षेपतः बिन्दुद्वयं बिन्दुत्रयं पॉइंट्स बिन्दुद्वयं बिन्दुत्रयं मनसि अधुना आकलनं कृत्वा वयं समापयामः एतावता समालोचनेन अस्माभिः अद्य स्वीकर्तव्यः उपदेशः कः इत्युक्तौ स्वं स्वं कर्म जनः कुर्यात् इति एकः तच्च कथं कुर्यात् सात्विकः कर्ता यः तद् लक्षणं लिखित्वा अथवा लिखित्वा इत्युक्ते पुस्तके एव इति नास्ति मस्तके अपि लेखितुं शक्यते लिखित्वा संस्थाप्य पुनः पुनः आत्मपरिशीलनम् अहम् एवं भवामि न वा इति इदं द्वितीयं तृतीयं च एवम् अनुसरणसमये गुरूणाम् आचार्याणां च सङ्गः अपेक्ष्यते यदि न लभ्यते कश्चन दूरे वसति इति चिन्तयन्तु यदि न लभ्यते तदा किं करणीयं शास्त्रम् आचार्यः अतः इदं त्रयं मनसि स्थापनीयं सर्वदा एव इदं मनसि वयं स्मरामः भगवान् सर्वशक्तः परमात्मा अस्मान् अस्माकं प्रयत्नेषु अनुगृह्णातु इति सम्प्रार्थ्य समाप्तिपाठः क्रियते सर्वे पठितुं शक्नुवन्ति तत्र दृश्यते सर्वस्तरतु दुर्गाणि सर्वो भद्राणि पश्यतु सर्वसद्बुद्धिमान् सर्वत्र नन्दतु दुर्जनः सज्जनो भूयात् सज्जनः शान्तिमाप्नुयात् शान्तो मुच्येत बन्धेभ्यो मुक्तश्चान्यान् विमोचयेत् स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महीम् महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यम् लोकाः समस्ताः सुखिनो भवन्तु ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु पदार्थस्य औषधमिव महाराजानां भाषणम् अस्माकं कृते अत्यन्तं सुखप्रदम् अत्यन्तम् आनन्दप्रदं यथा स्वभावचपलाः दुरेखाः इतस्ततो डयमानाः कुसुमैकपात्रं प्राप्य तदन्तस्थं मधु पीत्वा शान्ताः कृतार्थाश्च भवन्ति सेयं स्थितिः अस्मदादिनां वयं महाराजानां वचनामृतम् आस्वाद्य कृतार्थाः सञ्जाताः तेषां भाषणे कर्मयोगः इत्ययम् अंशः प्रतिपादितः अपि च विविधव्याख्यानेभ्यः कर्मयोगः सुष्ठुः प्रतिपादितः कर्मयोगस्य सामाजिकः कः पक्षः समाजे तस्य कः उपयोगः इति महाराजपादैः स्पष्टं प्रदर्शितः अस्मभ्यम् अतः महाराजेभ्यः साष्टाङ्गं प्रणतयः धन्यवादाः अस्मन् महाविद्यालय पक्षतः विनिवेद्यन्ते धन्यवादाः अधुना धन्यवादज्ञापनार्थं संयोजकमहोदयाः सम्प्रार्थ्यन्ते आसनं वयं सर्वे श्रुतवन्तः
वयं सर्वे ब्रह्मसागरे निमज्जिताः ईदृशं भाषणं श्रवणेन वयं सर्वे आप्लुताः जाताः परन्तु अस्य महाविद्यालयस्य सुविधिरोपि वर्धितो जातः एषां महाभागानां भाषणेन वयं सर्वे तृप्ताः जाताः तस्मात् कारणादेभ्यो महाभागेभ्यो धन्यवादं विनिवेद्य मया विरम्यते। अधुना अन्तिमः शान्तिपाठः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। अत्रैव प्रथमं सत्रं समाप्तिमेति। श्वः द्वितीयं सत्रम् आरप्स्यते। आगामिनि दिवसे द्वितीय